ताराबलं चन्द्राबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे स्मृयुगस्मरामि कुर्यात् सदा मङ्गलम् सर्वेषु कार्यु सकलात्तनीनां भागात् सत्यवति सरस्वती नाम विधातपत्ते वधूवरेभ्यातु वरदा भवन्तु सावधानस्तु मुहूर्तः सावधान सुलग्ने सावधान कुर्यात् सदा मङ्गलम् भद्रं कर्णे विशृणुयाम देवाः भद्रं वदोमाक्षवयत्रात्रीरन्धैरुत्तवागं सुप्तनोभो वशमेव देवायुधं यदायुः दत्तन इन्द्रो वृद्धत्रवादत्तनो भूताविश्ववेदाम् स्वस्तिरन्तरिक्षविस्तरेण स्वस्तिरभद्रदधातुः शतमानं भवति शतायुत्पुरुषेन्द्रिय आयुष्येवेन्द्रिय प्रतिष्ठते तदेव लग्नं शिथिरन्तु देवाः ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे स्मृयुगस्मरामिः कुर्यात् सदा मङ्गलम् सावधानस्तु मुहूर्तः सावधान सुलग्ने सावधान कुर्यात् सदा मङ्गलम्